స్టార్ట్. నా పేరు సురేంద్ర అండి. నేను ఒంగోలు నుంచి మాట్లాడుతున్నాను. మా మదర్ గారు ధనలక్ష్మి గారు, మా ఫాదర్ కృష్ణయ్య గారు, మా భగవద్గీత మేడం గారు సుధావాణి గారు. నేను ఫస్ట్ చాప్టర్ చెప్పుకున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ ప్రథమోऽధ్యాయः శ్రీమద్భగవద్గీత అర్జున విషాద యోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవः మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. సంజయ ఉవాచ దృష్ట్వా తు పాండవాनीकं వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్ పశ్యైతాం పాండుపుత్రాణాం ఆచార్య మహతీం చ మూం యుధాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమతా అత్ర శూరా మహేశ్వాసాః భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథాః దృష్టకేతుశ్చేకితానః కాశీరాజశ్చ వీర్యవాన్ पुरुजित् कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तम नायका मम सैन्यस्य सैन्यार्थं तान् ब्रवीमि ते। अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः భవాన్ భీష్మశ్చ భవాన్ नानाशस्त्रप्रहरणं భీష్మశ్చ కర్ణశ్చ. भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं निनद्योश्चैः दिव्यौ शङ्खान् प्रदध्मतुः ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत् ततः श्वेतैर्हैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं महाशङ्खं पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्राणां
हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहम् योद्धुकामानवस्थिता कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेऽहम् य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्त्वा ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा स्वसुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं संस्थितं सीदन्ति मम गात्राणि हृदय सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपधुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः स्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति यद्यप्येते न पश्यन्ति लोभोपहतः भोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च तकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम्
कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः तन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिता वयं धार्तराष्ट्र अहो बत यद्राज्य महत् सुख अहो बत यद्राज्य महत्पापं सुखलोभे त्वं व्यवसिता वयं यद्राज्यसुखलोभेन तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रैरणो हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे प्रथमोऽध्यायो नाम अर्जुनविषादयोगः। అది అర్జున విషాద యోగో నామ అండి, ప్రథమో నామ కాదు. అర్జున విషాద యోగో నామ ప్రథమోధ్యాయ. ఆ రెండు ఇటు అటు వచ్చినాయి. మళ్ళీ చెప్పండి అది. ఓం తత్సదితి. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। కరెక్ట్. ఆ 46 లో కూడా ధార్త రాష్ట్ర, అది ధార్త రాష్ట్రే అన్నారు. అదొకటి చిన్న కరెక్షన్. మళ్ళీ స్టార్టింగ్ నుంచి వస్తే ఫోర్త్ శ్లోకంలో మహారథాహ కాదది మహారథ, ద్రుపదశ్చ మహారథ అది. ఆ కింద మహారథాహ దీన్ని కూడా పెట్టేశారు. అదొకటి. పౌండ్రం దద్మౌ, కొంచెం మహాప్రాణాలు అక్కడక్కడ మిస్ అవుతున్నాయండి, కొంచెం గట్టిగా చెప్పండి. ఆ, ఎక్కడ దద్మౌ అక్కడ కూడా కొంచెం గట్టి మహాప్రాణం రావాలి. ఏవ ముక్తో అది ఏవ ముక్త్వా అన్నారు. ఇది 16 శ్లోకంలో, 16లో, 16లో కాదు, ఏవ ముక్తో హృషికేశ దానిలో ముక్తవో అది ముక్త్వా అన్నారు. అలా చిన్న చిన్నవి ఏవో ఒకటి ఉన్నాయి, పెద్దవి కాదు కానీ అవి కూడా కరెక్షన్ ఉంటే, లేకుండా ఉంటే బాగుంటది. మహాప్రాణాలు కొంచెం మిస్ అయినాయండి, అంతకన్నా ఏం లేదు. బాగానే చెప్పారు మొత్తం. మాడ్యూల్ టెస్ట్కి రెడీ అయిపోండి. ఓకే అండి.